नमो नमः। मम नाम तर्जलिम्बाणी अस्ति। अहं डॉक्टर सुभाष आयुर्वेदा रिसर्च इंस्टिट्यूट पठामि। अहं जीर्णदुर्गनगरं परिचय दास्यामि। जीर्णदुर्गनगरं गुजरात राज्ये अस्ति। जीर्णदुर्गनगरं गिरनार पर्वतस्य समीपम् अस्ति। इदं प्राचीनसंस्कृते संस्कृतं च अस्ति। इदानीं मम मित्रः जीर्णदुर्गनगरस्य विषये अधिकं वक्तुम् आगच्छति अस्ति। जीर्णदुर्ग नगरस्य स्थापना सप्तदश त्रिशत सतेतमे वर्षे मोहम्मद शेर खान बाबी इत्यनेन कृता। जीर्णदुर्गनगर भारतस्य एकम् ऐतिहासिक नगरम् अस्ति। अयं गुजरात राज्यस्य सौराष्ट्र प्रदेशं स्थित अस्ति। जीर्णदुर्गनगर गुजरात राज्यस्य एकं मण्डलम् अस्ति। प्राचीन काले जीर्णदुर्गनगरम् अशोक सम्राटस्य शासन आसीत्। मध्ययुगे 1142 वर्षे जीर्णनगरे मोहम्मद बेगडा राजस्य शासनम् आसीत्। सप्तदशसप्ततितमे वर्षात् 9 वर्षपर्यन्तं जीर्णदुर्गनगरे बाबीनवाबानां शासनम् आसीत्। मोहम्मद शेर खान तेषां प्रमुखः आसीत्। जीर्णदुर्ग नगरे अशोकस्य शिलालेख, भवनाथ मंदिर एवं गिरनार पर्वत सन्ति। जीर्णदुर्ग नगरे नरसिंह सरोवर एवं दामोदर कुंड स्तः। जीर्णदुर्ग नगरे दातार एवं नरसिंह मेहता सरोवर स्तः।